सभ्यजातीनां निर्दोषाणां हि प्राणिनां हिंसनं नैव कर्तव्यं सत्सङ्गिभिः कदाचन। यागादिके च कर्तव्ये सिद्धान्तं साम्प्रदायिकम् अनुसृत्य हि कर्तव्यं हिंसारहितमेव तत्। मत्वापि यज्ञशेषं च वापि देवनिवेदितं मांसं कदापि भक्ष्यं न सत्सङ्गमाश्रिते जनैः। कस्यापि ताडनं नैव करणीयं कदाचन। अपशब्दापमानादिसूक्ष्महिंसापि नैव च। संस्थाकीर्तिधनद्रव्य स्त्रीपुरुषादिकार्तये मानेशाक्रोधकस्यापि हिंसां नैव समाचरेत्। मनसा वचसा वापि कर्मणा हिंसने कृते तस्थितो दुह्यते नूनं स्वामिनारायणो हरिः। आत्मघातोऽपि हिंसैव न कार्योत कदाचन। वचनकरबन्धाध्ये द्विषभक्षादिभिस्वता दुःखलज्जाभयक्रोधरोगाद्यापत्तिकारणात् धर्मार्थमपि कश्चिद्धिरन्यान्न स्वं न वा परम्। तीर्थेऽपि नैव कर्तव्यमात्मघातो मुमुक्षुभिः नैवाविमोक्षपुण्याप्तिभावात् कार्यस्तत्र च। भगवान् सर्वकर्तासि दयालु सर्वरक्षकः स एव नाशकः सर्वसंहारः।